मानापहारकं पायसम्। कस्मिंश्चित् ग्रामे सुन्दरः नाम भूस्वामी आसीत्। तस्य पित्रार्जिता स्वार्जिता च सम्पत्तिः महती आसीत्, किन्तु सः महाकृपणः आसीत्। तथापि एवं हि श्रूयते स्म, सुन्दरस्य गृहे भोजनसमये कोऽपि अतिथिः भवेत् एव इति। अत्र कारणम् अपि आसीत्। प्रतिदिनं मध्याह्नस्य भोजनात् पूर्वं द्वारे स्थित्वा अन्ये ग्रामीणाः यथा शृणुयुः तथा मया सह भोजनं कर्तुम् अभ्यागतः कोऽपि अस्ति किम् इति उच्चस्वरेण वदति स्म सुन्दरः। परन्तु वीथ्यां यदि साधूनाम् आगमनं दृश्यते तर्हि झटिति सः गृहस्य अन्तः गत्वा द्वारस्यापि पिधानं करोति स्म। एकस्मिन् दिने रामः नाम कश्चन दरिद्रः जीवनोपायम् अन्विष्यन् पत्न्या सह तं ग्रामम् आगतवान्। ग्रामे यदा विचारितवान् तदा तेन ज्ञातं यत् सुन्दरः नाम कश्चन उदारः धनिकः अस्ति। तस्य गृहे किमपि कार्यं लभ्येत इति। रामः सुन्दरस्य गृहं गत्वा विनयेन उक्तवान्, आर्य, भवान् मह्यं मत्पत्न्यै च यदि कार्यं दास्यति तर्हि आवां भवता दीयमानेन वेतनेन जीवनं यापयन्तौ आजीवनं भवतः सेवां करिष्यावः इति। तस्मिन् समये सुन्दरं परितः ज्येष्ठाः केचन आसन्। सर्वेषां पुरतः मम मानः नागच्छेत् इति चिन्तयन् सुन्दरः रामस्य पत्नीं च कार्यार्थं स्वीकृतवान्, किन्तु वेतनस्य विषयं तु न उक्तवान्। सुन्दरस्य गृहस्य पृष्ठतः काचन पुरातनगोशाला आसीत्। तत्र रामः पत्न्या सह वासम् आरब्धवान्। रामः गृहकार्येण सह क्षेत्रे अपि कार्यं करोति स्म। रामस्य पत्नी गृहकार्याणि करोति स्म। द्वाभ्यां सम्यक् कार्यं कारयन् सुन्दरः ताभ्यां न्यूनं वेतनं यच्छति स्म। तत् वेतनं रामस्य तस्य पत्न्याः च उपहारार्थमपि अपर्याप्तं भवति स्म। अतः तौ प्रतिदिनं यवागुं कृत्वा तया लवणं मिश्रीकृत्य हरितमरीचिकाद्वयेन सह भोजनं कृतवन्तौ दिनानि यापयन्तः स्म। सुन्दरस्य गृहे कदापि पाकस्य अवशेषः किञ्चिदपि न भवति स्म। यथा किञ्चिदपि न शिष्येत तथा पाकं करोति स्म सुन्दरस्य पत्नी। एतदेव कार्यं यदि अन्यत्र क्रियेत तर्हि उपहारार्थं वा धनं लभ्येत। अतः इतः गच्छावतावत् इति वदति स्म रामस्य पत्नी। सुन्दरस्य गृहं त्यक्तव्यम् इत्येव रामस्यापि इच्छा आसीत्, किन्तु सुन्दरस्य कृपणतां दृष्ट्वा नितरां खिन्नः सः निर्णीतवान् आसीत् यत् योग्येन क्रमेण सुन्दरं बोधयित्वा एव मया इतः निर्गन्तव्यम् इति। अतः रामः सुन्दरविषयकम् असन्तोषेण भङ्ग्यन्तरेण प्रकटयति स्म। यदा रामः भोजनार्थम् उपविशति तदा रे पायसं सिद्धं वा? शीघ्रम् आनयतु भवती। शर्करां किञ्चित् अधिकं योजयतु। आगमनसमये राजकदलीफलद्वयम् अपि आनयतु इति उच्चैः पत्नीं वदति स्म। तस्य पत्नी यवाग्वा किञ्चित् लवणं मिश्रीकृत्य तया सह हरितमरीचिकाद्वयम् अपि आनीय तस्य पुरतः स्थापयति स्म। प्रतिदिनं रामः पत्नीं पायसं राजकदलीफलं च आनयतु इति यत् वदति स्म तत् सुन्दरस्य पत्नी शृणोति स्म। पायसं बहु प्रियम् आसीत् तस्याः। विवाहस्य अनन्तरं सा पायसस्य रुचिमेव न दृष्टवती आसीत्।
राजकदलीफलस्य आस्वादनस्य अवकाशः तु दूरपास्तः एव आसीत्। रामः यदा पत्नीं सूचयति स्म तदा कथनध्वनिश्रवणात् एव तस्याः मुखे लालारसः उत्पद्यते स्म। खादनेच्छा च तीव्रा भवति स्म। पायसखादनेच्छां सोढुम् अशक्ता सा पायसस्य विषयं पतिम् उक्तवती। एतत् श्रुत्वा सुन्दरस्य महत् आश्चर्यं जातम्। अल्पं वेतनं प्राप्नुवन्तौ अपि एतौ प्रतिदिनं पायसं कदलीफलं च कथं स्वीकर्तुं शक्नुतः इत्येव न ज्ञातं सुन्दरेण। अतः राममेव पृष्ट्वा ज्ञातव्यम् इति चिन्तितवान् सः। अनन्तरदिने रामः यदा कार्यार्थम् आगतवान् तदा सुन्दरः तेन सह सम्भाषणं कुर्वन्, भोः, भवतः जीवने न्यूनता कापि नास्ति खलु इति पृष्टवान्। अस्मादृशानां जीवनं न्यूनतारहितं कथं वा भवेत् इति उक्तवान् रामः खेदेन। तदा सुन्दरः, किमर्थं भवान् दरिद्रः इव सम्भाषणं करोति? प्रतिदिनं भवान् पायसं पिबति इति, राजकदलीं खादति इति च अहं जानामि, इति च अहं न जानामि इति चिन्तितवान् वा भवान् इति पृष्टवान्। सत्यं, विशिष्टं पायसं सेव्यते अस्माभिः। सौभाग्यवशात् मम पत्नी तादृशं पायसं सम्यक्तया करोति। तदेव सारयते अस्मज्जीवने इति उक्तवान् रामः। तर्हि सिद्धं यत् पायसम् अल्पमूल्येन एव सज्जीकर्तुं शक्यते इति चिन्तितवान् सुन्दरः। कानिचन दिनानि अतीतानि। अथ कदाचित् सुन्दरस्य पुत्रीं द्रष्टुं पार्श्वग्रामतः कश्चन भूस्वामी पुत्रेण बान्धवैः च सह आगतवान्। 10,000 आगतान् दृष्ट्वा एव सुन्दरस्य हृदयस्तम्भनं जातम् इव। वधूदर्शनार्थम् आगतानां कृते भूरिभोजनं तु व्यवस्थापनीयम् एव आसीत् खलु। भूरिभोजनस्य व्यवस्थापनं तु अपरिहार्यम्। अतः व्यये वा किञ्चित् न्यूनता कथञ्चित् सम्पादनीया इति चिन्तितवान् सुन्दरः। तदा सुन्दरस्य मनसि कश्चन उपायः स्फुरितः। सः रामम् आहूय, राम, झटिति आपणं गत्वा पायसार्थम् आवश्यकानि वस्तूनि भवता प्रतिदिनं यानि खाद्यन्ते तानि फलानि च आनयन्तु। पायसं भवतः पत्नी एव सज्जीकरोति। व्ययस्य न्यूनीकरणविषये तु विशेषावधानं भवतु इति उक्तवान्। अधुना योग्यः अवकाशः प्राप्तः मया इति चिन्तयन् रामः आपणतः तण्डुलखण्डान् आनीय पत्न्यै दत्त्वा कर्णे रहसि किमपि उक्त्वा अतिथिभ्यः पाकं सज्जीकरोतु इति तां सूचितवान्। अतिथयः वधूपरीक्षां कृत्वा मुहूर्तादिकं च निश्चित्य मध्याह्ने भोजनार्थम् उपविष्टवन्तः। सुन्दरस्य पत्नी परिवेषणं कर्तुं लज्जाम् अनुभवन्ती रामस्य पत्नीम् एव सूचितवती यत् अद्य भवती एव परिवेषयतु इति। सर्वेभ्यः प्रथमं पायसं परिवेषयतु इति सुन्दरः रामस्य पत्नीम् आदिष्टवान्। रामस्य पत्नी यवागूपात्रम् आनीय एकैकस्य पर्णे अपि यवागूं परिवेशितवती। स्वस्य पर्णे स्थापितं पदार्थं दृष्टवतः वरस्य पितुः परमेश्वरस्य मुखं रोषेण अवमानेन च आरक्तं जातम्। भोजनारम्भात् पूर्वम् एव अतिथीनां मुखे जातं परिवर्तनम् अभिज्ञाय सुन्दरः, एतत्तु पायसं भवतां निमित्तम् एव अद्य विशेषतया सज्जीकारितवान् अस्मि। कदलीफलेन सह पायसस्य खादनम् अमृतसेवनायते इति उक्तवान्। तदा परमेश्वरः कोपेन उत्थाय, बहु समीचीनः मनुष्यः भवान्। अस्माकम् अपमाननार्थम् एव एवं कृतं भवता। एतादृशस्य भवतः सम्बन्धः किमर्थं करणीयः? यवागुं परिविश्य
पायसं परिविष्टम् इति वदति खलु भवान्? वयं यवागुपायसयोः भेदं किं न जानीमः? इति वदन् स्वबान्धवान् उत्थाप्य शीघ्रं ततः निर्गतवान्। एषः विषयः क्षणाभ्यन्तरे ग्रामे प्रसृतः अभवत्। रामस्य तस्य पत्न्याः च कार्यं दृष्टवतः सुन्दरस्य कोपः आगतः। सः क्रोधेन रामं निन्दितवान्। अये दुष्ट, भवान् पत्नीद्वारा पायसं कारयामि इति उक्त्वा यवागुं कारयित्वा अतिथीनां पुरतः मम अपमाननं कृतवान् खलु इति। सुन्दरस्य गृहे किं प्रवृत्तम् इति ज्ञातुं तावता तत्र बहवः उपस्थिताः आसन्। तेषां पुरतः रामः शान्ततया एव उक्तवान्, श्रीमन्, दरिद्राणां जीवने यवागुः एव पायसायते इति भवान् न जानाति किम्? भवता दीयमानेन वेतनेन वयं ऋतेयवाग्वाः किं पायसं सज्जीकर्तुं शक्नुयाम? प्रतिदिनं यत् पायसं भवन्तः सज्जीकुर्वन्ति तदेव सज्जीकारयतु इति खलु सूचितम् आसीत् भवता। अतः अतिथयः यदा आगताः आसन् तदा तथैव कारितं मया। अत्र मम कः दोषः इति। एतत् श्रुत्वा सुन्दरस्य प्राणाः गताः इव। किं कर्तव्यतामूढः सः मौनम् आश्रितवान्। भवान् सुन्दरं सम्यक् बोधितवान् इति रामं श्लाघितवन्तः सर्वे ग्रामवासिनः। कथा समाप्ता।